శ్రీ గణపతి గాయత్రి మంత్రం. తలచిన కార్యమునందు విజయము చేకూరుటకు ఈ మంత్రం 108 సార్లు జపించవలెను. ఓం తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నోదంతి ప్రచోదయాత్. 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 ఓం తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నోదంతి
प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः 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 प्रचोदयात्।
पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय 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 विद्महे
वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय
ओमकाराय धीमहि तन्नो दन्तिहि प्रचोदयात्। ओम तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिहि प्रचोदयात्। ॐ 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 तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नो
मोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति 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 हि
प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तिः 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 प्रचोदयात्।
ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ
पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय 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 विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्।